साकार निराकार उपासनम् इति विषयः। राष्ट्रीय संस्कृत विश्वविद्यालयः तिरुपति। सभायै नमः। अधिमञ्चं विराजमानेभ्यः आचार्येभ्यः तथा समुपस्थितेभ्यः गुरुवर्गेभ्यश्च प्रणिपत्य साकार निराकार उपासनम् इत्यमुं शीर्षकम् अभिलक्ष्य ईषत् आचक्षे। भूमान्याः अखिलभुवनमण्डले लब्धजन्मनां कीटादि ब्रह्मपर्यन्तानां सकलानामपि जीवानां लोकोत्तरकल्याणाय चतुर्वर्गफलसाधनाय च कल्पद्रुमसदृशोऽयं वेदः नितरामेव आराध्यते। अमुस्मिन्नेव वेदगर्भे जगतः कृत्स्नोऽपि विषयः गर्भीभूतत्वात् ससर्पो भीतो वेदे सर्वज्ञानमयो हि सः इति भणितिः निनादते। अतः एतादृशस्य परमेश्वरस्य निःश्वासभूतोऽयं वेदः इति। तर्हि कोऽयम् ईश्वरः, किमस्ति अस्य स्वरूपं, तस्य साकारः अथवा निराकारः इत्यादि बहवः विषयाः बहव्यः शङ्काः अस्माकं मानसपटले प्रस्फुटन्ति। मान्याः, अहं तु बालः, स्वल्पश्च कालः, विषयस्तु विशालः। तर्हि कथं वा वक्तुं शक्यन्ते स्वल्पस्मिन् काले एतादृशस्य परमेश्वर कृष्णस्य ईश्वरस्य नाम साकारम् उत निराकारस्वरूपम् अथापि किञ्चित् प्रयतते। भूमान्याः, ईश्वरस्य साकारत्वं तथा अथापि निराकारत्वम् उभयत्वम् अपि शास्त्रेषु इतरशास्त्रेषु दर्शनशास्त्रेषु दृश्यते। यथा नाम आदौ वेदान्तदृष्ट्या तदनन्तरम् इतरशास्त्रदृष्ट्या च अस्माभिः किञ्चित् आलोच्यते। तत्र आदौ सत्यं ज्ञानानन्तं ब्रह्म इति ईश्वरस्य स्वरूपलक्षणं नाम साकारस्वरूपं दृश्यते। एवञ्च ईश्वरस्य ब्रह्मसूत्रस्य द्वितीयसूत्रे अस्माभिः पश्यामश्चेत् तत्र नाम अयमात्मा द्वितीयसूत्रे पश्यामश्चेत् जन्माद्यस्य यतः इत्यपि नाम तत्र ईश्वरस्य तटस्थलक्षणम् अस्माभिः श्रूयते। नाम स्वरूपलक्षणे ईश्वरस्य साकारत्वम् अथापि निराकारत्वम् उभयत्वम् अपि दृश्यते। इदानीं यस्मात् जगत् जायते, यस्मिन् तिष्ठति, यस्मिन् विलीयते तद् ब्रह्मा इति। तद् जन्मादि इत्यत्र जन्मस्थितिभङ्ग इति समासार्थः भवति। एतदेव भवति ईश्वरस्य तटस्थलक्षणम्। इदानीं यदि पश्यामः ईश्वरस्य साकारलक्षणम् इति चेत् शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् इत्यत्र ईश्वरस्य अस्मिन् श्लोके ईश्वरस्य साकारत्वं प्रतिपादितं। तर्हि निराकारत्वं किमिति विचिकित्सायाम् उच्यते। तत्र श्वेताश्वेतर्याः आमनन्ति नाम अपाणिपादो जपनो गृहीता पश्यत्यचक्षुः सशृणोत्यकरणः न वेत्ति वेत्यन्न च तस्यास्ति वेत्ता तमाहुरग्रं पुरुषं प्रपद्ये। नाम इत्यत्र ईश्वरस्य नाम तटस्थलक्षणं श्रूयते। इदानीं नाम साकारत्वं निराकारत्वम् उभयत्रमपि दृश्यते। एवमेव नाम ईशावास्य उपनिषदपि विवक्षितम् अस्ति यत् तदे जति तन्ने जति तद्दूरे तदवन्तिके तदन्तरस्य सर्वस्यस्तदो सर्वस्य आस्य बाह्यतः। नाम तत् एजति तन्न एजति नाम तत् एजति नाम एजुर्कम्पने इति धातुः भवति। नाम तत्र चलनं भवति। नाम ईश्वरस्य एजति इत्युक्ते तत् चलनं भवति, तन्न एजति इत्युक्ते ईश्वरस्य चलनं नाम कम्पनं न भवति इति आशयः तद् ब्रह्म। एवमेव तत्र नाम ईश्वरस्य तत्र न तद् दूरे भवति, तद् अन्ते अपि भवति। नाम सर्वेषां प्राणिनाम् अनन्तकोटिब्रह्माण्ड नायकस्य सर्वेषां प्राणिनाम् अन्तर्भूतिः स वर्तते। न बहिः अपि वर्तते, स अन्तोऽपि वर्तते। नाम स दूरे अपि अस्ति, स बहिः अपि अस्ति। एवञ्च ईश्वरस्य नाम एतद् भवति ईश्वरस्य तटस्थलक्षणं। नाम इत्यत्र ईश्वरस्य किमपि साकारशब्दाः न श्रूयन्ते, अतः ईश्वरस्य इत्यत्र निराकारलक्षणं भवति। एवमेव बौद्धाः शून्यवादिनः भवन्ति इति जानन्ति भवन्तः। नाम बौद्धाः निराकारत्वम् अङ्गीकुर्वन्ति, ते सर्वं शून्यमिति प्रकटयन्ति। एवमेव प्रकारेण ईश्वरस्य नाम निराकारस्वरूपं बहुत्र विवक्षिताः सन्ति। इदानीम् ईश्वरस्य साकारस्वरूपाः सगुणत्वं किमिति चेत् पश्यामश्चेत् तदेवाग्नेस्तदादित्यस्तद्वायुस्तद्चन्द्रमाः तदेव शुक्रं तद् ब्रह्म तदापस्तत् प्रजापतिः इत्यत्र नाम साक्षात् यजुर्वेदः श्रूयते। तद् नाम
ईश्वरस्य एकस्मिन्नेव तत्त्वे नाम सूर्य ब्रह्मा वायुवादि सर्वेपि देवाः अत्रैव अन्तर्भवन्ति। अतः श्रीमद्भगवद्गीतायाम् अपि विश्वरूपदर्शने श्रूयते यत् वायुर्यमोऽग्निर्वरुणः शशाङ्कः प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्तेस्तु सहस्रकृत्यः पुनश्च भूयोऽपि नमो नमस्ते। नाम एकस्मिन्नेव तत्त्वे सूर्यचन्द्र एकस्मिन्नेव विष्णुतत्त्वे सूर्यचन्द्रादि वायुअग्न्यादि सर्वेपि अन्तर्भवन्ति। अतः ईश्वरस्य इत्यत्र साक्षात् स्वरूपलक्षणम् अस्माभिः द्रष्टुं शक्यन्ते। अतः एकं सद्विप्रा बहुधा वदन्ति इन्द्रं यमं मातरिस्वानमाहुः। एवमेव तदेव अग्नितत्त्वं तदेव सूर्यतत्त्वं तदेव चन्द्रतत्त्वं तदेव वायुतत्त्वम् इति वर्तन्ते। तर्हि उपासकाः यत् कथं स्तुन्वन्ति एकैव तत्त्वम् इति प्रश्ने सति नाम उपासकाः न बहुविध उपासकाः भवन्ति लोके। नाम यथा केचित् शैवाः केचित् वैष्णवाः केचित् शाक्ताः ते कथं तावत् उपासनादिकं कुर्वन्ति। नाम कथम् एकैव तत्त्वं सर्वेपि स्तुन्वन्ति बहवः नाम सर्वेपि स्तुन्वन्ति कथं तावत् अतः उच्यते एवं नाम ईश्वरस्य तत् स्वरूपं नाम वायुर्यमग्निर्वरुणः शशाङ्कः तदनन्तरम् ईश्वरस्य यत् सर्वेपि नाम एकैव तत्त्वं यत् सर्वे पश्यन्ति नाम यं सैवा समुपासते शिव इति ब्रह्मेति वेदान्तिनो बौद्धा बौद्ध इति प्रमाणपटवः कर्तेति नैयायिकाः अर्हन्नित्यथ जैनशासनरतः कर्मेति मीमांसकाः सोऽयम्भो विदधातु वाञ्छितफलं त्रैलोक्यनाथो हरिः। नाम इत्यत्र एकेनैव तत्त्वे नाम अनेके नैके उपासकाः एकमेव तत्त्वं स्वीकृत्य बहुधा वदन्ति। एवमेव प्रकारेण यास्काचार्येण निरुक्तस्य प्रथमाध्याये एवमपि कथयति ईश्वरस्य नाम केचित् पुरुषविधाः भवन्ति केचित् अपुरुषाः भवन्ति केचित् उभयविधाः भवन्ति। नाम तत्र तत्र मन्त्रेषु गच्छति शृणोति कथयति एवं यत् क्रियापदानि दृश्यन्ते तत्र तत्र मन्त्रेषु यथा वज्रहस्तः आह्वानं करोति शृणुतामातयध्वम् इत्यत्र नाम अस्माकम् आह्वानं शृणु इति कथयति। तर्हि नाम कर्णाभ्यां राहित्ये सति कथं तावत् तत् शृणोति इति प्रयोगः भवति पश्यति इति प्रयोगः भवति। नाम चक्षुर्भ्याम् अभावे कथं तावत् तच्चक्षुर्भ्यां पश्यति इति प्रयोगः भवति। एवमेव एहि सूर्यसहस्रांशो तेजरासो जगत्पते अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकरः इत्यत्र एहि नाम अस्माभिः सर्वैः सूर्याय अस्माभिः अर्घ्यं दीयते तत्र एहि इति कथयामः। नाम आगच्छामः न आह्वयत यदि पद्भ्यां राहित्ये सति पद्भ्यां विना कथं तावत् आह्वयामः। एवमेव प्रकारेण ईश्वरस्य साकारत्वं वर्तन्ते निराकारत्वमपि वर्तन्ते। ये केचन साकारवादिनः भवन्ति ते तावत् साकार नाम ते स्वं पक्षं मतं न स्वं पक्षं दर्शयन्ति। ये निराकारवादिनः भवन्ति ते तावत् तेषां मतं प्रकटयन्ति। नाम न केवलं निरुक्ते एव वर्तते एवमेव पुरुषविदाः नाम अपुरुषविदाः अपि भवन्ति। नाम यथा निराकारवादिनः न अपुरुषवादिनः ते वदन्ति ईश्वरः नास्त्येव ईश्वरस्य निर्गुणं न स्वरूपं नास्त्येव तद् निराकारः निर्विकल्पः तस्य स्वरूपं न दृश्यते इति कारणात् ते ईश्वर नाम अपुरुषाः भवन्ति। एवमेव उभयविधाः अपि वर्तन्ते। न केवलं विष्णोः एव अपि तु रुद्रस्यापि नाम साकारस्वरूपम् अस्माभिः द्रष्टुं शक्यते। विजयं धनुः कपल्यो विशल्यो बाणवाम् उत अनेसन्नस्याय इषव आभुरस्य निषङ्गतिः। नाम कश्चन यजमानः स्तौति भोः रुद्रः ज्यारहितं विशल्यः नाम विशल्यं रहितं धनुर्धत्वा आगच्छ। नाम यदि हस्तं विना कथं तावत् धनुर्धारणं करोति स रुद्रः। एवं प्रकारेण ईश्वरस्य साकारत्वं निराकारत्वं सर्वत्र नाम वेदेषु सौतेषु नाम सारदर्शनेषु च अपि ईश्वरस्य साकारत्वं निराकारत्वं वर्तन्ते। नाम निष्कर्षरूपेण कथयामि यत् नाम ईश्वरस्य यत् साकार नाम ये साकारवादिनः भवन्ति नाम ये तावत् निर्गुणं निराकारं निर्विकल्पं च मन्यन्ते ते तावत् कथम् उपासनादिकं कुर्वन्ति न ते तावत् स्व नाम अध्यात्म नाम ध्यानद्वारा समाधिद्वारा
चिंतन शक्ति द्वारा सो ईश्वरं नाम निर्गुणं निर्विकल्पं ईश्वरं प्रति स्वर्गं प्रति यतन्ते। तथैव ये साकारवादिनः भवन्ति ते होम पूजादिकं च कृत्वा ईश्वरे नाम स्वं संस्थाप्य नाम ईश्वरस्य साकारत्वं प्रकटीकुर्वन् एवमेव प्रकारेण स्वं स्वर्गं प्रति यतन्ते इत्युक्त्वा मया विरम्यते विस्तरात्। धन्यवादाः। एकः प्रश्नः। अत्र प्रश्नः ईश्वरस्य ये आकाराः भवन्ति साकारश्चेत् आकारवान् इत्यर्थः। आकाराः भवन्ति ते आकाराः तद्भिन्ना वा न वा तदभिन्नाश्च श्रोतव्यं प्रथमं श्रोतव्यम् अनन्तरं पूर्वपक्षस्य अनुवादः कर्तव्यः अनूद्य तस्य उत्तरं दातव्यम्। ब्रह्मणः यदि आकाराश्चेत् ते भिन्नाः वा न वा भिन्नाश्चेत् ते भिन्नाः ये आकाराः सन्ति भिन्नाः आकाराः ये सन्ति तत् स्वस्य न भवन्ति। यथा अस्माकं शरीरं अनन्तरं जीवः तस्य सम्बन्धः कः। यदि आकाराः स्वस्यैव स्वस्वरूपभूताश्चेत् ते नित्याः वा अनित्याः वा नित्याश्चेत् तदाकाराः साकार एव भवेत् सर्वदा निराकारस्तु न भवति। यदि आकारः अनित्यश्चेत् नश्यति चेत् स्वरूपं नष्टमित्यर्थः। एवं भवता आकारस्य भेदेपि अभेदेपि उभयथा समर्थनं कथं क्रियते इति वक्तव्यम्। अनूद्यतां प्रथमं पूर्वपक्षः अनुवक्तव्यः। किं महोदय? पूर्वपक्षानुवादः कर्तव्यः। वस्तुतः ईश्वरस्य पार्श्वे नाम तस्य महाभाग्यात् नाम ईश्वरस्य नाम महाभाग्यकारणात् मम प्रश्नः पूर्वपक्षः अनुवक्तव्यः। अब दूसरे भी बोल सकते हैं, फिर उसका उत्तर दीजिए। यह प्रश्नः श्रीमद्भिः पृष्टः प्रश्नस्य कः आकारः पूर्वं प्रतिपाद्यतां तदनन्तरम् उत्तरो देयः। श्रीगुरुभ्यो नमः। नमः सभायै सभापतिभ्यश्च। महोदयाः पृष्टवन्तः तत्र भगवति नाना आकाराः वर्तन्ते तत्र आकारेषु भेदः वर्तते वा न वा इति। यतः रामकृष्णादिरूपेषु भेदः नितरां दृश्यते एव। तत्र भेदः नाम रूपभेदात् तदाश्रितचैतन्येपि भेदः अवश्यम् अङ्गीकर्तव्यः एव। अतः स्वस्वरूपेपि भेदः अङ्गीक्रियते वा इति एकः प्रश्नः। तत्र स्वस्वरूपे स्वस्य आकारः स्वस्मात् भिन्नो वा न वा इति प्रथमः प्रश्नः। स्वस्य आकारात् स्वस्य आकारः स्वस्मात् भिन्नो वा न वा इति। भिन्नं नास्ति तस्य स्वरूपम् इति वक्तुं कामये। यतः द्वैतसिद्धान्तमाश्रित्य अहं वच्मि चेत् तत्र नेहनानास्ति किञ्चन इति श्रुतिवाक्यस्य अर्थपरिकल्पने रामकृष्णादिरूपेषु यथा नानात्वं नास्ति इत्येवम् उच्यते। अतः तस्य स्वरूपे भेदः नास्ति इत्येव अर्थः श्रूयते। आचार्य जी अनुमत है एक प्रश्न की अनुमत है आचार्य जी? हाँ पूछिए। अब जी पूछा जाए। ईशावास्योपनिषद प्रतिपादित करता है सर्वं खल्लुमिदं ब्रह्म यत् किंचित जगत्याम जगत। रामचरितमानस में गोस्वामी जी कहते हैं ईशावास्यमिदं ब्रह्म यत्किंच जगत्याम जगत। शुद्ध पाठ कर लीजिए, मैं संस्कृत का विद्यार्थी। ईशावास्यमिदं सर्वम। हाँ वो आचार्य जी सब्जेक्ट टू करेक्शन। पहले क्षमा मांग लो, मैं संस्कृत का विद्यार्थी नहीं हूँ, कानून का हूँ। आप लोगों से टूटा फूटा जो सीख पाया हूँ अशुद्ध उच्चारण आप लोग उसको सही करिएगा। ईशावास्यमिदं सर्वम यत् किंचित जगत्याम जगत। सब्जेक्ट टू करेक्शन बाय योर स्कॉलरली पीपल। फिर मानस में कहते हैं गोस्वामी जी कि सिया राम मैं सब जग जानी करहूँ प्रणाम जोर जुग पानी। तो ब्रह्म के स्वरूप को उनके सिया राम, जहाँ तक मैं समझ पाता हूँ व्याख्याएं, कि सिया राम को उन्होंने ब्रह्म का स्वरूप माना है।
और इसी संसार, वो कहते हैं ये संसार जगत कुछ नहीं है, सिया राम का ब्रह्म का स्वरूप है। इसलिए मैं दोनों हाथ जोड़ करके इसी संसार को प्रणाम करता हूँ। किस संसार को? जो दृश्यमान जगत है, संसार है। यही उपनिषद कहता है कि इस ब्रह्मांड में जो कुछ भी है वह सब ब्रह्ममय ही है, ब्रह्म से इतर कुछ नहीं है। वो वाल्मीकि कृत वासिष्ठ, योग वासिष्ठ आचार्य जी सही कर दीजिएगा, मेरा विषय नहीं है, मैं अनधिकृत चेष्टा कर रहा हूँ, तो उस ग्रंथ का नाम आप सही कर लीजिएगा, योग वासिष्ठ क्या कहलाता है। वो कहते हैं कि इस श्लोक भूल रहा है, नहीं याद है, कि जो कुछ इस संसार में उत्पन्न हुआ है अब तक ब्रह्म ही उत्पन्न हुआ है। ब्रह्म से इतर यहाँ कभी न कोई उत्पन्न हुआ है, न उत्पन्न होता है। जो कुछ दिख रहा है, नहीं दिख रहा है, केवल और केवल ब्रह्म ही है। तो फिर ये सगुण निर्गुण का कहाँ विभेद है, जैसा गोस्वामी जी बहुत सरल तरीके से रखते हैं, जैसा उपनिषद कहता है। ये विभेद कहाँ से आया? क्यों कहा जा रहा है कि सगुण कुछ और है, निर्गुण कुछ और है? सगुण ही निगुण ही नहीं कछ भेदा, गोस्वामी जी ने ही स्पष्ट किया है। अगली पंक्ति मेरे को विस्मृत है, आप लोग बताइएगा कि हाँ आचार्य जी बोल रहे हैं। तो हम जैसे सामान्य अध्ययन वालों को यही स्पष्ट है अभी तक कि सगुण निर्गुण में कुछ भेद नहीं है, दृष्टि का भेद है, बुद्धि का भेद है, तात्विक दृष्टि से कहीं कोई भेद नहीं है। सनातन धर्म की इस अवधारणा को उन लोगों को जो निराकार ब्रह्म की उपासना करते हैं वो अनुचित नहीं है। अगर उस अपरस्य एकस्य कृते अवकाशः अस्ति वा इदानीं? पञ्चमः गणः पृष्ठः अपि इदानीं स्वीकर्तुम् आयोजकाः जानीयुः, समयः अस्ति वा न वा। तत्र ईशावास्यमिदं सर्वम् इत्यत्र तु एवं समर्थनं क्रियते। ईशावास्यं नाम ईशेन आश्रितं, नाम ईशेन सम्बद्धं वर्तते इदं जगत् इति। कथं नाम स्वस्य अन्तर्यामित्वेन तत्र सम्बद्धः वर्तते इति कृत्वा सर्वान्तर्यामी इत्यपि कृत्वा तत्र रामकृष्णादिरूपेषु च अभेदः वर्तते इति वदन्ति। तत्र यदि जगत् इति वदामः तदा अद्वैतिनां मतम् अन्यत् वर्तते, द्वैतिनां मतम् अन्यत् वर्तते। अहं तु द्वैती अस्मि, अतः द्वैतरीत्या एव उत्तरं दातुं शक्नोमि। तत्र जगत् नाम ईश्वरस्य मायया उत्पन्नं वर्तते जगत् इत्यपि उच्यते। स्वस्य सृष्टिः अस्ति माया, अतः स्वस्य यत्र स्वातन्त्र्यं वर्तते तत्र सर्वत्रापि सः भवितुं शक्नोति इति एकं समाधानं। किञ्च वेदे सः विभुः व्याप्तः सर्वान्तर्यामी इत्यपि श्रुतत्वात् जगदन्तर्यामी अस्ति, जगद्व्यापी अस्ति, अतः सर्वमपि ब्रह्मैव इति केचन आमनन्ति। तत्र तेषां दृष्टिभेदः वर्तते, परन्तु सर्वत्रापि अन्तर्यामित्वेन वर्तते। यतः इदानीं बिम्बप्रतिबिम्बभावं पश्यामश्चेत् अथवा लोके अग्निर्माणवकः इति पश्यामश्चेत् तद्गत कञ्चन धर्मं दृष्ट्वा अग्निरेव माणवकः इति एवं श्रूयते। तद्वत् अत्रापि तदन्तर्यामित्वेन तत्र भेदे सत्यपि अभेदः क्वचित् गम्यते इति कृत्वा तत्र सर्वत्रापि स एव अस्ति, सर्वं ब्रह्ममयमेव अस्ति, अत्र यत् चैतन्यं दृश्यते तत् सर्वं ब्रह्मैव अस्ति इत्येवं वदन्ति इति तत्र समाधानं वक्तुं शक्यते इति। अत्र प्रश्नः अस्ति आचार्याः, अत्र विषयः अस्ति साकार निराकार उपासनम् इति। अत्र उपासनं नाम किम् इति किञ्चित् उच्यते? उपासनं नाम तत्र मोक्षमार्गे मोक्षोपायेषु अन्यतमः उपायः वर्तते उपासना इति। तत्र उपासनायामपि भेदः वर्तते। साकार उपासना निराकार उपासना नाम तत्र बिम्बोपासना तदेव उपासनं नाम किम् इति? उपासनं नाम ध्यानम् इति स्वीकर्तुं शक्यते। ध्यानम् इत्यस्य ध्यानं नाम मानसिक क्रिया इति स्वीक्रियते।
कीदृशी क्रिया इति कीदृशी नाम भक्तिपूर्विका क्रिया। तत्र अन्यत् सर्वमपि असारमस्ति, केवलं यत् वस्तु वर्तते ब्रह्मरूपं वस्तु तदेव सारं वर्तते इति कृत्वा तस्मिन्नेव ब्रह्मणि मनः निधाय तस्य निरन्तरस्मरणरूपा या प्रक्रिया वर्तते सा एव ध्यानमित्युच्यते। बाधकालीनेच्छाजन्यं ज्ञानम् इत्यादिकं नास्ति वा महोदय? बाधकालीनेच्छाजन्यं ज्ञानं बाधकालीन तथा इच्छा शालग्रामे हरिः इति उच्यते। शालग्रामो विष्णुरिति, तत्र शालग्रामः शिलाखण्डः इति विज्ञायते, तथापि तत्र विष्णुबुद्धिः इच्छया क्रियते। तन्नामोपासनं प्रतीकोपासनं वा भवतु, विग्रहे उपासनं वा भवतु। प्रतीकोपासनम् इत्युच्यते। प्रतीकालम्बनोपासकाः अप्रतीकालम्बनोपासकाः इत्यपि तत्र भेदः वर्तते एव। तत्र उपासनायामपि क्रमः वर्तते। भवद्भिः एकनिमेषः एकः प्रश्नः वर्तते, यदि अनुमति चेत् पृच्छामि। पृच्छन्तु नाम। भवद्भिः प्रतिपादितं साकार उपासनम् एवं निराकार उपासनं, तन्मध्ये भवद्भिः आस्तिक एवं नास्तिकमतयोः अपि प्रतिपादनं सम्यक्तया कृतं। तर्हि तस्मिन् एकः प्रश्नः वर्तते। महर्षि व्याकरणाचार्य पाणिनिमुनिना अष्टाध्यायी इति ग्रन्थः विरचितं। तस्मिन् एकः सूत्रः वर्तते, अस्ति नास्ति दिष्टयोर्मतिः। अस्ति मति परमात्मनि इति आस्तिकः, नास्ति मति परमात्मनि इति नास्तिकः इति तु अर्थद्वयं स्पष्टः एव, परन्तु दिष्टः इति शब्दस्य वयं कथम् अर्थः क्रियते अस्माभिः? साकार निराकार एवं आस्तिक नास्तिक मतयोर्मध्ये भवतः चर्चा। साकार निराकारवादस्य आस्तिक नास्तिकवादस्य च सम्बन्धः नास्ति, भवता प्रतिपादितम्, अतः नैव। तत्र कुतः नाम तेषां महोदयानां प्रश्नः एवम् आसीत्, रामकृष्णादिरूपेषु स्वरूपविषये प्रश्नः आसीत् इत्यतः तस्य स्वरूपविषये उत्तरणसमये एवम् उक्तं वर्तते, परन्तु तस्य अत्र नैव सम्बन्धः। प्रतिपादनसमये भवता महोदयैः उक्तम्, अतः पृच्छामि महोदय। एष प्रश्नः कमपि एकं दलं प्रति न गच्छेत्, केनापि उत्तरितव्यम्। परमात्मनि मतिः अस्ति न वा इत्यत्र परमात्मनि मतिः अस्ति इत्यतः आस्तिकः, परमात्मनि मतिः नास्ति इत्यतः नास्तिकः इति नास्ति। वेदप्रामाण्यं यैः स्वीक्रियते स आस्तिकः, वेदप्रामाण्यं यैः न स्वीक्रियते स नास्तिकः इति अर्थः अस्ति। पाणिनिमुनिना इत्थमेव भाष्यं कृतं वा? नास्तिको वेदनिन्दकः इति श्रूयते। नास्तिको वेदनिन्दकः इति मनुस्मृत्यनुगुणं, किन्तु व्याकरणसूत्रानुगुणं परलोके यस्य बुद्धिरस्ति सः आस्तिकः, यस्य नास्ति सः नास्तिकः इति सूत्रानुगुणं समाधानं भवति। तत्र तेषां प्रश्नः दिष्टः इत्यस्मिन् आसीत्, तर्हि तस्य दिष्टम् इत्यस्य को अर्थः इति प्रश्नः खलु? दैवं दिष्टं भागधेयं भाग्यं। समयो जातः। करताडनेन वयम् अभिनन्दनं कुर्यामः सर्वेषां, येन अस्माकमपि ईषत् तन्द्रा अपगता स्यात्। अनन्तरं षष्ठः गणः स्वकीयं विषयं चिनुयात्। षष्ठसङ्ख्याकः गणः